Harihi Om Shri Gurubhyo Namaha Shri Krishnaya Namaha. Welcome all to this Gita chanting practice session. So today we'll be starting 10th chapter. You would have noticed we've done 9 chapters now, which is half of the Bhagavad Gita. So 9 more chapters to go. Well done everyone who's been practicing so far with us. Okay, so let's start today's shlokas. नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। वक्ष्यामि हितकाम्यया। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुःसुरगणाः न मे विदुःसुरगणाः प्रभवं न महर्षयः। प्रभवं न महर्षयः। अहमादिर्हि देवानां अहमादिर्हि देवानां महर्षीणां च सर्वशः। महर्षीणां च सर्वशः। न मे विदुःसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुःसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च यो माम यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु
असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः बुद्धिर्ज्ञानसमं मोहः क्षमा सत्यं दमः शमः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः सुखं दुःखं भवो भावः भयं च भयमेव च भयं चाभयमेव च बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च। अहिंसा समता तुष्टिः अहिंसा समता तुष्टिः तपोदानं यशो यशः तपोदानं यशो यशः भवन्ति भावा भूतानां भवन्ति भावा भूतानां मत्त एव पृथग्विदाः मत्त एव पृथग्विधाः अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा चत्वारो मनवस्तथा मद्भावा मानसा जाताः मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः येषां लोक इमाः प्रजाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः एतां विभूतिं योगज्ञाननिर्धूताम्
योगं च एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन सोऽविकम्पेन योगेन युज्यते नात्र संशयः। युज्यते नात्र संशयः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते। मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् इति मत्वा भजन्ते माम् बुधा भावसमन्विताः। बुधा भावसमन्विताः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते माम् बुधा भावसमन्विताः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणाः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम् बोधयन्तः परस्परम् कथयन्तश्च माम् नित्यम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च रमन्ति च। तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानाम् तेषां सततयुक्तानाम् भजतां प्रीतिपूर्वकम् भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तम्। ददामि बुद्धियोगं तम् येन मामुपयान्ति ते। येन मामुपयान्ति ते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगं तम्
येन मामुपयान्ति ते। Thank you, Sureshji. Okay, let's start practice. So who wants to go first? Let's go back to. I'll do that. Thank you, Ajit. ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। ये तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। Radhika is not here. यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसाम्मोहः क्षमा सत्यं दमः शमः सुखदुःखं भवो भावः भयं चाभयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्तः एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमां प्रजाः। एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजन्तां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। Okay. Any doubts, anyone in this? So, yeah, next. Just on the Can you, Go ahead, Aditi. Netaji, can Yeah. you sing that Name Viduh Suragana? I mean, I know, but Yeah. still to be sure that Viduh, then Su is not stressed, isn't it? I stress it sometimes. Yeah, no. Sue is stressed. You're correct. Sue is stressed, but No, can you sing just and show me yeah, once? sure. Yeah, Huh? sure. Yeah, I'll do that. Yeah. Okay, the previous one. Yeah. न मे विदुःसुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः. Is that okay? So Su is stressed, isn't it? Because Sue I is was, stressed. Yes. yeah. Thank you. And Thank you. just one more, that
There are many sirs. I mean, after Correct. the Visarga, there is many sirs there. So I was, Correct. yeah. Correct. I Yes. usually used to stress, but somebody told me you should. I don't know. I only got confused. So Yeah. yeah, We have those thank you. rules, isn't it? The same rules for Yeah, same rules. Yeah, Sanskrit rules. Yeah. Yes. Thank Ajit ji, you were. Yeah, sorry, just the ninth one. Yeah. Is that Madgat? Gata? Does it come as Gata or is it Madgat? Is Madgata Prana. It's a it's a full isn't it? It's not Okay, Madgata. Okay, thank you. Machita Madgata Prana. And which one was it? Shloka 4. Yes, Shama Satyam Dama Shamaha. Again, Shamaha, Sha, we have to stress there. Maybe And Dukham is, because there's a Ka, you have to use say her before that. So Dukham. So that is, correct. So Suresh did chant them in the right way. Yeah. Okay, so any other questions? Okay, if there are no other questions, let's all say Shri Krishna Arpanamastu, Shri Krishna Arpanamastu, and we'll join the Upanishad Chintana. you. Shri Krishna Arpanamastu. Hare Krishna.